श्रीपराशरभट्टार्यः श्रीरङ्गेशः पुरोहितः श्रीवत्साङ्कस्सुतः श्रीमान् श्रेयसे मे अस्तु भूयसे। सप्तप्राकारमध्ये सरसिजमुकुलोद्भासमाने विमाने कावेरीमध्यदेशे मृदुतरफणिराट्भोगपर्यङ्कभागे निद्रामुद्राभिरामं कटिनिकटशिरः पार्श्वविन्यस्तहस्तम् पद्माधात्रीकराभ्यां परिचितचरणं रङ्गराजं भजेऽहम्। कस्तूरीकलितोर्ध्वपुण्ड्रतिलकं कर्णान्तलोलेक्षणम् मुग्धस्मेरमनोहराधरदलं मुक्ताकिरीटोज्ज्वलम् पश्यन्मानसपश्यतो हररुचेः पर्यायपङ्केरुहम्। श्रीरङ्गाधिपते कदानुवदनं सेवेय भूयोऽप्यहम्। कदाहं कावेरीतटपरिसरे रङ्गनगरे शयानां भोगीन्द्रे शतमखमनिश्यामलरुचिम् उपासीनः क्रोशन्मधुसूदन नारायण हरे मुरारे गोविन्देत्यनिशमनुनेष्यामि दिवसान्। कदाहं कावेरी विमलसलिले वीतकलुषो भवेयं तत्तीरे श्रममुषीवसेयं घनवने। कदा वा तत्पुण्ये महति पुलिने मङ्गलगुणं भजेयं रङ्गेशं कमलनयनं शेषशयनं। पूगीकण्ठद्वयस सरसस्निग्धनिरोपकण्ठाम् अविर्मोद स्तिमित शकुनानूदित ब्रह्मघोषाम्। मार्गे मार्गे पदिक निवहै रुन्त्यमानापवर्गाम् पस्येयं तां पुनरपि पुरीं श्रीमतीं रङ्गधाम्नी। न जातु पितामृतमूर्छितानां न कौकसां नन्दनवाटिकासु रङ्गेश्वरत्वत्पुरमाश्रितानां रध्यासुना मन्यतमो भवेयम्। अपन्निकृष्टस्य निकृष्टजन्तोः मिथ्यापवादेन करोषि शान्तिम्। ततो निकृष्टे मयि सन्निकृष्टे कां निष्कृतिं रङ्गपते करोषि। श्रीरङ्गं करिशैलमञ्जनगिरिं तार्क्ष्याद्रिसिंहाचलौ श्रीकूर्मं पुरुषोत्तमं च बदरीनारायणं नैमिषम्। श्रीमद्वारवती प्रयागा मधुरायोध्या गया पुष्करं सालग्रामगिरिं निषेव्य रमते रामानुजोऽयं मुनिः। श्रीपराङ्कुशः श्रीरङ्गेशः पुरोहितः श्रीवत्साङ्कस्सुत श्रीमान् श्रेयसे मे अस्तु भूयसे। जय श्रीमन्नारायण।